वेलकम टू EPG पाठशाला। स्वागतं भवद्भ्यः। त्रयोदशः पाठः प्रचलति। अस्मिन् पाठे मुख्याः अंशाः भवन्ति दूराद्धूते च हैः प्रयोगे हैहयोः गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम् अप्लुतवदुपस्थिते इत्यादीनि सूत्राणि विचार्यन्ते। तत्र प्रथमं दूराद्धूते च इति सूत्रम्। दूरात् हूते च इति पदच्छेदः वाक्यस्य टेः प्लुतः उदात्तः इत्यधिकारे इदं सूत्रं। तत्र हूतम् इत्यस्य आह्वानम् इत्यर्थः। एवञ्च दूरात् आह्वाने यद्वाक्यं तस्य टेः प्लुतः स्यात् इति सूत्रार्थः। उदाहरणं सक्तून् पिब पिब देवदत्ता इति। अस्मिन् वाक्ये देवदत्ता इत्यत्र अन्ते तकारोत्तरवर्तीयः अकारः सः टिः भवति, तस्य प्लुतः। एतत् सूत्रम् अधिकृत्य शेखरे केचन विचाराः प्रवृत्ताः, तान् पश्यामः। सूत्रे दूरपदेन किं विवक्षितम् इति विचारः। तत्र शेखरे वाक्यं दृश्यते। यावति देशे प्राकृतप्रयत्नोच्चारितं सम्बोध्यमानः न शृणोति किन्तु अधिकं प्रयत्नम् अपेक्षते तावत् दूरम् इति। इत्युक्ते ह्वानक्रियापेक्षं दूरत्वम् आश्रीयते, न तु श्रोतृपुरुषापेक्षं। तथा हि यदा श्रोता स्वाभाविकप्रयत्नेन उच्चारितं न शृणोति दूरे विद्यमानत्वात्, तदा अधिकप्रयत्नम् आदाय आह्वानं क्रियते, तदा तु स शृणोति तदा स दूरे विद्यते इत्युच्यते। तादृशमेव दूरत्वं सूत्रस्थदूरपदेन विवक्षितम् इति। इदानीं दूरादाह्वानम् इत्यनेन किं विवक्षितम्? अत्र शेखरे विद्यते दूरादाह्वानञ्च दूरात् बोधनस्य उपलक्षणं न तु सम्बोधनविभक्तिनियामकस्य अभिमुखीकृत्य बोधनरूपस्य सम्बोधनस्य उपलक्षणम्। आगच्छतु भवान् देवदत्तः इत्येवम् आह्वानस्यापि सम्भवात् इति। तदाशयः दूरादाह्वानम् इति सम्बोधनमात्रोपलक्षणम् इति तत्त्वबोधिनीकारादयः आहुः। तन्न समीचीनं। तथा सति आगच्छतु भवान् देवदत्तः इत्यादि स्थले प्लुतो न सिद्ध्येत्। तथा हि सम्बोधनं नाम अभिमुखीकृत्य बोधनम्। अभिमुखीकरणञ्च सम्बोधनप्रथमान्तपदेन भवति खलु। तथा च यत्र सम्बोधनप्रथमान्तप्रयोगपूर्वकं दूरादाह्वानं तत्रैव सूत्रमिदं प्रवर्तेत। आगच्छतु भवान् देवदत्तः इत्यादि स्थले सम्बोधनप्रथमान्तपदप्रयोग अभावात् प्लुतः न सिद्ध्येत् इति। तथा सति दोषः। तस्मात् दूरादाह्वानम् इत्यनेन दूरात् बोधनम् इत्येतावानेव अर्थः ग्राह्यः। अत्र भाष्यमपि प्रमाणं। तथा हि आकडारादेका संज्ञा इति सूत्रे नदीगुरुसंज्ञयोः समावेशे किं फलम् इति विचारावसरे गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम् इत्यनेन विहितप्लुतः वात्सीबन्धुः इत्यादि स्थलेपि सिद्ध्यति इति इत्युक्तं भाष्ये। वात्सीबन्धुः इत्यत्र सम्बोधनप्रथमान्तत्व अभावात् कथं तदुदाहरणत्वं स्यात्? तस्मात् दूरात् ज्ञापनमात्रं दूरादाह्वानम् इति स्वीकरणीयम् इति नागेशस्य अभिप्रायः। शेखरे अनन्तरं विद्यते उपलक्षणत्वात् असत्यपि आह्वाने भवति तदाह सक्तून् इत्यादि इति। दूरादाह्वानम् इत्यत्र यदि यथाश्रुतार्थः स्वीक्रियेत तर्हि आगच्छ देवदत्त इत्येवं
यत्र आह्वानमस्ति तत्रैव प्लुतः स्यात्. आगच्छ इत्येवम् आह्वानं यत्र अस्ति तत्रैव प्लुतः स्यात्. तस्मात् दूराद् आह्वानम् इति दूरात् बोधनस्य उपलक्षणम् इति स्वीकृतम्. तथा च आह्वान अभावेपि प्लुतः सिद्ध्यति. यथा सक्तून् पिब देवदत्ता इत्युदाहरणे आह्वानं नास्ति, तथापि प्लुतलाभः. अनन्तरं शेखरे विद्यते अत्रापि दूराद्धूते इत्येतत् अनुवृत्तस्य पदस्य इत्यस्य विशेषणं तेन हूयमानार्थवाचिनः पदस्यैव तेः प्लुतः तच्च रूढं यौगिकं वा इत्यन्यदेतत् इति. तद् विवरणं प्रत्यभिवादे अशूद्रे इत्यत्र अधिकृते पदस्य इत्यत्र प्रत्यभिवादे इत्यस्य विशेषणतया अन्वयस्वीकारात् यथा प्रत्यभ्युद्यमानार्थवाचिनः पदस्यैव तेन सूत्रेण प्लुतः, तथा अत्रापि दूराद्धूते इत्येतत् अधिकृते पदस्यैत्यत्र विशेषणम् इति स्वीक्रियते. तथा च दूराद्धूते यत् पदं तदन्तस्य वाक्यस्य टेः प्लुतः इति निष्कृष्टः सूत्रार्थः. एवञ्च हूयमानार्थवाचिनः पदस्यैव प्लुतः अनेन विधीयते. सक्तून् पिब देवदत्ता इत्यत्र हूयमानः अर्थः देवदत्तः, तद्वाची देवदत्तशब्दः, तदन्तं वाक्यं सक्तून् इत्यादि. हूयमानार्थवाची च पदं रूढं यौगिकं वा भवितुमर्हति. यथा सक्तून् पिब गोपाला इत्यादि स्थले गोपाला इत्येतत् यौगिकं भवति. एतावान् शेखरे विचारः प्रस्तुतः. अनन्तरं हैहे प्रयोगे हैहयोः इति सूत्रम्. अत्र सूत्रे दूराद्धूते वाक्यस्य प्लुतः इति पदानि अनुवर्तन्ते. नियमार्थत्वम् अङ्गीकृत्य वृत्तिकारादिरीत्या इदं सूत्रं कौमुद्यां व्याख्यातं. तथा हि एतयोः प्रयोगे दूराद्धूते यद्वाक्यं तत्र हैहयोरेव प्लुतः स्यात्. हे राम राम है इति. है हे इति सम्बोधनद्योतकौ शब्दौ. लोके केवलाभ्यामपि है हे शब्दाभ्यां सम्बोधनं दृश्यते. तस्मात् हूयमानार्थवाचकत्वं हूयमानार्थद्योतकत्वं वा तयोरस्ति. तथा च आगच्छ देवदत्त हे इत्येवं वाक्यान्ते प्रयुज्यमानयोः तयोः दूराद्धूते च इत्यनेन प्लुतः सिद्ध्यत्येव. अनन्त्ययोरपि गुरोरनृतो अनन्त्यस्यापि एकैकस्य प्राचाम् इति सूत्रेण सिद्ध्यति प्लुतः. ततश्च प्लुतविध्यर्थमिदं न आवश्यकं, किन्तु नियमार्थमिदं. तथा हि है हे पदवति वाक्ये यस्मिन् वाक्ये है शब्दो वा हे शब्दो वा वर्तते तादृशे वाक्ये हैहयोरेव प्लुतः इति. प्रयोगग्रहण अभावे वाक्यान्त हैहे प्लुतः एव तद्वाक्य प्राप्त प्लुतान्तरं निवर्तयेत्. प्रयोगग्रहणे तु अन्त्यो वा अनन्त्यो वा यस्मिन् वाक्ये है शब्दः हे शब्दो वा अस्ति तत्र तयोरेव प्लुतः नान्यस्य इति नियमः सिद्ध्यति. शेखरे तत्र विधिसूत्रत्वम् अस्य प्रतिपादितं. केचित्तु इत्याहुः इत्यन्तेन वाक्यसमुदायेन. तथा हि है हे इत्यनयोः हूयमानार्थवृत्तित्वं नास्ति. तथा च दूराद्धूते च इत्यनेन वा गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम् इत्यनेन वा तयोः प्लुतः न सिद्ध्यति इति कृत्वा विध्यर्थमेव इदं वचनं. तत्र हैहयोः इत्यंशेन लभ्यः प्लुतः वाक्यान्त्यत्वे सत्येव भवति. वाक्यस्य टे प्लुतः इत्यधिकारात्. आगच्छ हे इत्युदाहरणं. द्वितीयेन हैहे इत्यंशेन अनन्त्ययोः प्लुतः लभ्यते. हे राम इत्युदाहरणं. प्रयोगग्रहणेन यत्र सम्बोधनप्रथमान्तप्रयोग अनन्तरं तयोः प्रयोगः
यथा राम हे इत्येवं तत्र सम्बोधनान्तप्रयोगेणैव आभिमुख्यस्य द्योतितत्वात् द्योत्य अभावात् अनर्थकयोः तयोः प्लुतसिद्ध्यर्थम् एवञ्च हैहयोरेवेति नियमाभावात् हैहे प्रयोगवति वाक्ये तयोरपि भवति अन्यस्यापि यथायोगं प्लुतः भवेदेव इति नागेशस्य सिद्धान्तः। अनन्तरं शेखरे विद्यते यत्तु अयं हूयमानार्थपदस्य टेः प्लुतस्य बाधकः तक्रकौण्डिन्यन्यायात् इति तन्न शिव हे इत्यादौ तस्य अप्राप्तेः तन्यायविषयाभावात् इति कश्चन पूर्वपक्षः निरस्तः। तथा हि तद्विवरणं भवति। दूराद्धूते च इत्यनेन वाक्यान्तस्य हूयमानार्थपदस्य टेः प्लुतः उच्यते। अनेन तु तस्यैव वाक्यस्य हैहे शब्दवत्वे सति विधीयमानप्लुतः तं प्लुतं बाधते। यथा ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय इत्युक्ते कौण्डिन्याय दधिदानस्य सम्भवेपि दधि न दीयते किन्तु तक्रमेव दीयते। एवं दूराद्धूतवाक्यानां टिः प्लवतां हैहे प्रयोगवतः वाक्यस्य हैहे शब्दः प्लवताम् इत्युक्ते हैहे प्रयोगवति वाक्ये टेः प्लवनस्य सम्भवेपि न प्लवते किन्तु हैहे शब्दः एव प्लवते इति हरदत्तस्य आशयः। तदयुक्तमिति इदानीं नागेशः प्रतिपादयति। तथा हि तक्रदानस्य दधिदानबाधकत्वं प्रति तदप्राप्तियोग्ये अचारितार्थ्यं बीजम्। प्रकृते दूराद्धूते च इति सूत्रस्य अप्रवृत्तिस्थले यदि हैहे सूत्रस्यापि अप्रवृत्तिः स्यात् तर्हि हैहे सूत्रस्य दूराद्धूतसूत्रबाधकत्वं वक्तुं शक्यते। परन्तु राम हे इत्यादौ सम्बोधनप्रथमान्तपदानन्तरप्रयुक्तयोः हैहयोः हूयमानार्थवृत्तित्व अभावात् तादृशस्थले दूराद्धूते चेति सूत्रस्य अप्रवृत्तिः तत्र हैहे सूत्रस्य चारितार्थ्यसम्भवात् तदप्राप्तियोग्ये अचारितार्थ्यं बीजम् अत्र वक्तुं न शक्यते इति कृत्वा हरदत्तोक्तं बाधकत्वं न युज्यते इति नागेशस्य अभिप्रायः। अनन्तरं गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् इति सूत्रस्य व्याख्यानम्। अत्र शेखरे दूरत्वञ्चात्र अविवक्षितं तेन प्रत्यभिवादे भोराजन्य इत्यस्य विषयेपि अस्य प्रवृत्तिः तद्विषयेपि उपलक्ष्य बोधनसम्भवात् सर्वप्लुतप्रकरणस्य तु न शेषः इति वाक्यं वर्तते। तद्विवरणं दूराद्धूते च इति सूत्रात् दूराद्धूतपदमनुवर्त्य दूराद्धूते यद्वाक्यं तस्य ऋद्भिन्नस्य अनन्त्यस्यापि गुरोः वा प्लुतः स्यात् इति सूत्रार्थः उच्यते। हूतशब्दस्य आह्वानम् इत्यर्थः। तच्च साक्षाद्बोधनस्य उपलक्षणं। दूरादित्यस्य अनुवृत्तिः वस्तुतः नास्ति, अनुवर्तनेपि तदर्थविवक्षा नास्ति। तथा हि प्रत्यभिवादे अशूद्रे भोराजन्यविषां वेति वाच्यं दूराद्धूते च इति त्रिभिः वचनैः वाक्यस्य टेः प्लुतो विहितः स एव अनन्त्यस्यापि अनेन सूत्रेण विधीयते। यदि दूरादित्यस्य विवक्षा स्वीक्रियेत तर्हि प्रत्यभिवादे अशूद्रे भोराजन्यविषां वेति वाच्यम् इति सूत्रद्वयविषये दूरादाह्वान अभावात् तद्विषये इदं सूत्रं न प्रवर्तयत। तत्र शेखरे वाक्यम् उक्तं सर्वप्लुतप्रकरणस्य तु न शेषः इति। तस्य कोऽर्थः यदि प्लुतप्रकरणे पठितानां सर्वेषामपि प्लुतविधायकसूत्राणां विषये सूत्रस्य अस्य प्रवृत्तिरिष्टा तर्हि वाक्यस्य टेः प्लुतः उदात्तः इत्यनेन सहैव अधिकारसूत्रतया इदं सूत्रं पठितं भविष्यति। तथा तु पाणिनिना न कृतम् इत्यतः प्रत्यभिवादे शूद्रे भोराजन्यविषां वेति वाच्यं दूराद्धूते च इति वचनत्रयस्यैव इदं सूत्रं शेषभूतं न तु अन्येषाम् इति स्वीकर्तव्यम्।
अनन्तरं शेखरे वाक्यमस्ति अपिशब्दः यथा प्राप्त टिसमुच्चयार्थः यदि तु गुरोः सन्निधानात् अन्त्यो गुरुरेव समुच्चीयेत तदा अन्त्यलघुमति अनन्त्यगुरौ एतस्य अन्त्यलघौ दूराद्धूते च इत्यादीनां दुर्वारत्वेन प्लुतसमावेशापत्तिः एकैकग्रहणं तु एतद्विहितानामेव पर्यायार्थं स्यात् तेन यत्र अन्त्योऽपि गुरुः अनन्त्यगुरुद्वयं वा तत्रैव पर्यायः स्यात् इति तस्य विवरणं सूत्रस्थेन अपिशब्देन किं समुच्चीयते इति विचारः अपिशब्देन यथा प्राप्त टिरेव समुच्चीयते इति स्वीकर्तव्यम् अनन्त्यस्य अन्त्यस्यापि ऋकारभिन्नस्य एकैकस्य गुरोः प्लुतः इति नार्थः किन्तु अनन्त्यस्य ऋकारभिन्नस्य एकैकस्य गुरोः प्लुतः वाक्यस्य टेरपि प्लुतः इत्येवं वाक्यस्य टेः इत्येतदेव प्लुत एव समुच्चीयते अन्यथा यस्मिन् वाक्ये अन्त्यो वर्णः लघुरस्ति अनन्त्याश्च सन्ति गुरवः तस्मिन् वाक्ये अन्त्यलघुवर्णे दूराद्धूते च इति सूत्रविहितप्लुतः प्राप्नोति तत्समकालमेव अनन्त्यगुरुषु गुरोरनृत इति सूत्रविहितः प्लुतः इति एकस्मिन्नेव वाक्ये प्लुतद्वयप्रसङ्गः एकस्यैव तु प्लुतः इष्यते ननु एकैकग्रहणेन प्लुतद्वयप्राप्तिः वारयितुं शक्यते खलु एकैकस्य इत्युक्तत्वात् कथं द्वयोः प्लुतः भवति इति चेत् तथा न शक्यते वक्तुं यस्मिन् वाक्ये अनन्त्यश्च अन्त्यश्च गुरुरस्ति अथवा यस्मिन् वाक्ये अनन्त्याः बहवः गुरवः स्युः तादृशस्थले एकैकस्यैव गुरोः प्लुतः इति कथनेन अनेकस्य गुरोः युगपत्प्लुतप्राप्तिः वारयितुं शक्यते एवञ्च तादृशस्थले चरितार्थम् एकैकग्रहणं वाक्यान्त्यलघौ दूराद्धूते च इत्येतत् सूत्रविहितप्लुतस्य पर्यायार्थं न उपयुज्यते इति अनन्तरं शेखरे विद्यते अनुदात्तं पदमेकवर्ज्यमिति तु त्रिपाद्यान्न प्रवर्तते इति तदाशयः वाक्यस्य टेः प्लुत उदात्तः इत्यधिकृत्य प्लुतो विधीयते यस्मिन् वाक्ये यस्य वर्णस्य स्थाने प्लुतः उदात्तो विधीयते तस्मिन् अन्येषां सर्वेषां वर्णानाम् अनुदात्तं पदमेकवर्ज्यमिति परिभाषया अनुदात्तस्वरो भविष्यति प्लुतोदात्तयोः सन्नियोगशिष्टत्वाच्च उदात्तविरहेण प्लुतो न भविष्यति तथा च तया परिभाषयैव प्रकृते अनेकप्लुतवारणं सम्भवति इति एकैकग्रहणं व्यर्थं खलु इति पूर्वपक्षः स्वरितत्वप्रतिज्ञानात् तस्याः परिभाषायाः त्रिपाद्याम् अप्रवृत्तिः इति स्वरितो वानुदात्ते पदादौ इति सूत्रे भाष्ये सिद्धान्तितत्वात् प्रकृतसूत्रे एकैकग्रहण अभावे अनेकप्लुतप्रसङ्गः स्यादेव तस्मात् तद्दोषपरिहाराय एकैकग्रहणम् आवश्यकम् इति सिद्धान्तः अनन्तरं शेखरे विद्यते प्राचामिति तु पक्षे सर्वेषां प्लुताभावार्थम् इति इत्युक्ते सूत्रे प्राचामिति पदं विद्यते तेनैव अनेकप्लुतवारणं सम्भवति तथा च एकैकग्रहणं पुनः व्यर्थम् इत्याक्षेपः प्राचामिति ग्रहणस्य विकल्पः फलं यदि एकैकग्रहणम् अकृत्वा अनन्त्यस्य गुरोः प्लुतः प्राचाम् इत्येव उच्येत तदा तदभावे वाक्यस्य टेः प्लुतः इति वचनेन विहितः प्लुतः स्यात् तथा च वाक्यस्य टेः प्लुतः अनन्त्यस्य गुरोः प्लुतः इति वचनयोरेव पर्यायेण प्रवृत्तिः स्यात् अनन्त्यस्य गुरोः प्लुतः इत्यनेन उच्यमानः प्लुतः युगपत् अनन्त्येषु बहुषु प्राप्नुयात् एकैकग्रहणे कृते तु तेनैव विकल्पे सिद्धे अनेकप्लुतवारणे च सिद्धे प्राचाङ्ग्रहणस्य प्रयोजनान्तरं व्याख्यायते तथा हि प्राचामिति पृथक् सूत्रम् गुरोरनृतो अनन्त्यस्याप्येकैकस्य इत्यत्र योगः विभज्यते
प्राजाम् इत्यत्र अयमर्थः। ततश्च सर्वप्लुतः विकल्पेन भवति इत्यर्थः तेन फलति। प्राजां मतेन सर्वप्लुतः भवति, सर्वः अपि प्लुतः प्राजां मतेन भवति इत्येव। सा च व्यवस्थितविभाषा। तथा हि अग्नीत्प्रेषणे परस्य च इत्यनेन विहितप्लुतः ओश्रावय आश्रावय इति शब्दद्वयं यज्ञकर्मणि प्लुतविशिष्टमेव उच्चारणीयम् इति तेन विधीयते। उद्धर आहर इत्यादौ उद्धरा उद्धर आहरा आहर इति विकल्पेन प्लावयितुं शक्यते। अग्नीदग्नीन् विहर इत्यत्र तु प्लुतो न कर्तव्य एव। एवञ्च अग्नीत्प्रेषणविषये यदिदं वैविध्यं तत् व्यवस्थितविभाषा आश्रयणेन भाष्ये समर्थितं। तदर्थं प्राचाम् इति उपयुज्यते। अनन्तरम् अप्लुतवदुपस्थिते इति सूत्रं व्याख्यातं। वेदस्य पदपाठे प्रक्षिप्यमाणः इति शब्दः उपस्थितः इत्युच्यते। उपस्थिते परे प्लुतः अप्लुतवद् भवति इति सूत्रार्थः। प्लुते अप्लुतसादृश्यम् अधिदिश्यते। अप्लुतस्य दीर्घस्य यथा प्रकृतिभावो नास्ति तथा अस्य प्लुतस्यापि प्रकृतिभावो नास्ति इति यावत्। यथा सुश्लोका इति वेदस्थं प्लुतविशिष्टं पदं पदपाठे उपस्थितपरगत्वे सुश्लोका इति इत्यत्र सन्धिं कृत्वा सुश्लोकेति इति प्रकृतिभाव अभावे एकादेशः क्रियते। सूत्रे अप्लुतवत् इति वत्कर्णस्य किं प्रयोजनम् इति इदानीं विचार्यते। अप्लुत उपस्थिते इत्येव सूत्रमस्तु, अप्लुतवत् इति मास्तु, तदा को दोषः इति चेत् पर्युदासमाश्रित्य अप्लुतः इत्यत्र पर्युदासमाश्रित्य उपस्थिते परे प्लुतस्य स्थाने प्लुतभिन्नः प्लुतसदृशः स्यात् इति सूत्रार्थः। प्लुतभिन्नः प्लुतसदृशः दीर्घ एव। अप्लुते विधीयमाने कारणस्य प्लुतस्य निवृत्तिः। कारणनिवृत्तौ प्रकृतिभावरूपं कार्यमपि न भविष्यति। अप्लुतवद्भावे विधीयमाने तु कार्यमेव निवर्तते, कारणं तिष्ठति। यद्यपि सुश्लोका इति सुश्लोकेति इत्यादौ प्लुतकार्यस्य प्रकृतिभावस्य निषेधे वा कारणस्य प्लुतस्यैव निषेधे वा नास्ति फले भेदः कोऽपि, तथापि प्रगृह्यस्थले फलभेदः अस्त्येव। तथा हि प्रगृह्यसंज्ञकानाम् अग्नि गुरु इत्यादीनां प्लुते कृते ततः उपस्थिते च परे हे अग्नि इति हे गुरु इति इत्येवं स्थिते प्लुतस्य कारणस्य निषेधे कृते प्लुत तत्कार्ययोरभावेपि प्रगृह्यत्व तत्कार्ये भवतः। ततश्च अग्नि इति गुरु इति इत्येवं रूपापत्तिः। अप्लुतवद्भावे तु प्लुतोऽपि सिद्ध्यति, प्रगृह्याश्रयः प्रकृतिभावोऽपि सिद्ध्यति। अग्नि इति गुरु इति इत्येव इष्टं रूपं लभ्यते। अत्र अग्नि इति दीर्घस्य स्थाने अग्नि इत्येवं प्लुते कृतेपि तस्य असिद्धत्वात् दीर्घस्यैव प्रगृह्यसंज्ञा। तदनुकरणभूते अग्नि इत्यत्रापि प्रकृतिवदनुकरणम् इति न्यायेन प्रगृह्यसंज्ञा। अनन्तरं शेखरे वाक्यमस्ति प्रसज्यप्रतिषेधेन व्याख्यानं तु न युक्तम् इत्यादि। अर्थात् अप्लुतवदुपस्थिते इत्यत्र यदि पर्युदासः सूत्रकृदभिमतः तर्हि लाघवात् अप्लुत उपस्थिते इति वा दीर्घ उपस्थिते इत्येव वा सूत्रतं स्यात्। तस्मात् अप्लुतवत् इति शब्दे प्रसज्यप्रतिषेधेन उपस्थिते परे प्लुतः प्लुतवत् न स्यात् इति व्याख्यानम् उचितम् इति कश्चन आक्षेपः। सः खण्ड्यते नागेशेन। तथा हि यदि प्रसज्यप्रतिषेधः आश्रीयेत
ततोपि लाघवानुरोधेन अष्टमाध्याये प्लुतप्रकरणे एव उपस्थिते न इति सूत्रितं स्यात्। तस्मात् षष्ठाध्याये कृतस्य सूत्रस्य पर्युदासेन व्याख्यानमेव लाघवात् युक्तम्। तत्र कश्चित् आक्षेपः, यदि पर्युदासः तर्हि अग्नी इति स्थिते अप्लुतवद्भाव प्रगृह्याश्रय प्रकृतिभावयोः युगवत् प्राप्तौ परत्वात् प्रकृतिभावं बाधित्वा अप्लुतवद्भावे अग्नी इति जाते प्रगृह्याश्रयस्य प्रकृतिभावस्य बाधितत्वात् अभावात् सवर्णदीर्घः प्राप्नोति। तस्मात् पर्युदासेऽपि दोष एव इत्याक्षेपः। तत्र समाधानम्, अग्नी इति प्लुतविशिष्टे स्थिते इति शब्दसमभिव्याहार अपेक्षत्वात् बहिरङ्गम् अप्लुतवद्भावं बाधित्वा वर्णमात्रापेक्षत्वेन अन्तरङ्गः प्रकृतिभावः एव प्रथमं प्रवर्तते। तथा च स दोषः पर्युदासे नास्ति। अनन्तरं शेखरे वाक्यं विद्यते, प्लुते कृतेऽपि तस्य असिद्धत्वात् दीर्घत्वबुद्धिवत् तद्गतं प्रगृह्यत्वम् अनुकार्ये सुलभम्। अनुकरणे तु प्रकृतिवदनुकरणम् इत्यतिदेशात् तत्त्वम् इति। अर्थात् वेदस्थः यः इति शब्दः तद्भिन्नः इति शब्दः उपस्थितः इत्युच्यते। अग्निशब्दस्य सम्बोधनप्रथमाद्विवचनान्तम् अग्नीपदम्। तत्र प्लुते कृते अग्नी इति। ततः इति शब्दे परे अप्लुतवद्भावेन प्लुताश्रयप्रकृतिभावनिवृत्तावपि प्रगृह्याश्रयप्रकृतिभावः भवत्येव। अस्मिन् उदाहरणे इति शब्दः अग्नीपदस्य अनुकरणत्वद्योतनार्थो वा भवितुमर्हति, पाठार्थो वा भवितुमर्हति। यदि पदपाठार्थः तर्हि अग्नि इत्यस्य अनुकरणत्वं नास्ति। अनुकरणत्वे तदभावे वा त्रिमात्रिकस्य कथं प्रगृह्यत्वम् इति प्रश्नः। अप्लुतवद्भावेन प्लुतकार्यमेव निवर्तते, न प्लुतस्य निवृत्तिः। तथा च ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण दीर्घस्य विहिता प्रगृह्यसंज्ञा कथमत्र भवेत्? अत्र समाधानं, प्लुतविधायकशास्त्राणि त्रिपादीस्थत्वात् प्रगृह्यसंज्ञाशास्त्रं प्रति असिद्धानि। ततश्च त्रिमात्रत्वे सत्यपि प्रगृह्यसंज्ञां प्रति दीर्घत्वात् प्रगृह्यसंज्ञा सिद्ध्यत्येव। तस्यां सत्यां तन्निबन्धनः प्रकृतिभावश्च सिद्ध्यति। अग्नीपदस्य अनुकरणत्वे तु द्विवचनान्तत्वाभावात् कथं प्रगृह्यसंज्ञा इति अन्यः प्रश्नः। तत्र समाधानं, प्रकृतिवदनुकरणमिति न्यायेन अनुकरणे प्रकृतिवद्भावः अतिदिश्यते। तथा च अनुकार्यस्य या प्रगृह्यसंज्ञा सा अनुकरणस्यापि सिद्ध्यति इति।